वन्देऽहं शीतलां देवी रासभस्था मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् यामासाद्य निवर्तेत विस्फोटकभयं महत् शीतले शीतले चेति यो ब्रूयाद्दाह पीडितः विस्फोटकभयं घोरं क्षिप्रन्तस्य प्रणश्यति यस्त्वामुदकमध्ये तु ध्यात्वा सम्पूजयन्नरः विस्फोटकभयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषपुंसस्त्वामाहुर्जीवनौषधम् शीतले तनुजान् रोगान् नृणान् हरसि दुस्त्यजान् विस्फोटकविदीर्णानां त्वमेकामृतवर्षिणी जलगण्डग्रहारोगा ये चान्ये दारुणा नृणाम् त्वदनुध्यानमात्रेण शीतले यन्ति संशयम् न मन्त्रो नौषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले धात्रीं नान्यां पश्यामि देवताम् मृणालतन्तु सदृशीनाभिर्मध्ये संस्थिताम् यस्त्वां सञ्चिन्तयेद्देवी तस्य मृत्युर्न जायते अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितैः उपसर्गविनाशाय परं स्वस्त्ययनं महत् शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः रासभोगर्दभश्चैव खरो वैशाखनन्दनः शीतलावाहनश्चैव दूर्वकन्दनिकृन्तनः एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुं न जायते शीतलाष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धा भक्तियुताय वे